वागर्थाविव सम्पृक्तौ वागर्थप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ। शरदिन्दुसुन्दररुचिश्चेतसी मे गिरां देवी अपहृत्य तमः सन्ततम् अर्थानखिलान् प्रकाशयतु। नमस्सर्वेभ्यः मित्राणि भवतां सर्वेषां हार्दं स्वागतम्। अधुना वयं साहित्यदर्पणस्य षष्ठपरिच्छेदे कार्यावस्थाः इत्यमुं विषयम् आधारीकृत्य ईषत् आलोचयामः। यद्यपि एसएसबी पाठ्यक्रमे कार्यावस्था विषये न वर्तते, परन्तु कार्यावस्थाः विना सन्धिनिर्माणं न शक्यते। अतः सन्धिः इति पठनात् पूर्वं कार्यावस्थाविषये अवश्यं ज्ञातव्यं। तर्हि इतः पूर्वं गतकक्षायां वयं अर्थप्रकृतयः इत्यस्मिन् विषये आलोचितवन्तः। तत्र बीजं बिन्दुः पताका प्रकरी कार्यम् इति एते अंशाः अस्माभिः आलोचिताः। तत्र अन्तिमा अर्थप्रकृतिः भवति कार्यम् इति। पश्यतु, अत्र लिखितमस्ति अपेक्षितं तु यत् साध्यम् आरम्भो यन्निबन्धनः समापनं तु यत् सिद्ध्यै तत्कार्यम् इति सम्मतम्। तर्हि तत् कार्यं भवति यस्य सिद्धये सर्वेपि पात्रविशेषाः नियुक्ताः भवन्ति, आरम्भः अपि भवति, निबन्धनः अपि भवति, एतत् सर्वं। परन्तु यत् कार्यं भवति, यथा रामचरिते रावणवधः इति उदाहरणं दत्तमस्ति, परन्तु तस्य कार्यस्य 5 अवस्थाः भवन्ति, 5 स्टेप्स्, 5 सिचुवेशन्स्। यथा अस्माकं जीवने वयं किमपि कुर्मः, किमपि कार्यं क्रियते, तस्य कार्यस्य 5 अवस्थाः भवन्ति। तथैव नाटकीयवस्तूनि अथवा नाटकस्य संरचनायां या अर्थप्रकृतिः भवति कार्यं, तस्य कार्यस्य पुनः 5 अवस्थाः वर्तन्ते। काः ताः अवस्थाः? तर्हि उच्यते अवस्थाः पञ्चकार्यस्य प्रारब्धस्य फलार्थिभिः आरम्भ यत्नप्राप्त्या सा नियताप्तिफलागमाः। तर्हि कार्यस्य 5 अवस्थाः। परीक्षायां प्रश्नः आगच्छति, कार्यस्य कति अवस्थाः सन्ति? कार्यस्य 5 अवस्थाः सन्ति। प्रारब्धस्य फलार्थिभिः नाम प्रारब्धस्य, यः कार्यं प्रारब्धवान् अथवा प्रारब्धस्य कार्यस्य इति चिन्तयतु। अत्र कार्यस्य इति विशेषणं, कार्यस्य इति पदस्य विशेषणं भवति प्रारब्धस्य, नाम कार्यं तु प्रारब्धं। तर्हि तस्य प्रारब्धस्य कार्यस्य 5 अवस्थाः भवन्ति। कैः प्रारब्धम् अस्ति कार्यं? फलार्थिभिः कार्यं प्रारब्धम् अस्ति। फलार्थिभिः प्रारब्धस्य कार्यस्य 5 अवस्थाः भवन्ति। फलार्थी, जिनको फल की प्राप्ति है, जो नाटक की नाटककर्ता या रचयिता या फिर नाटक में कोई भी पात्र कुछ कार्य का आरंभ करता है, वह फलार्थी है, फल पाने की इच्छा है उसमें। तर्हि फलार्थिभिः प्रारब्धं कार्यं भवति। कैः प्रारब्धं कार्यं? फलार्थिभिः। तर्हि फलार्थिभिः प्रारब्धस्य कार्यस्य, फल की इच्छा रखने वाले जो कार्य की आरंभ करते हैं, उस कार्य की 5 अवस्था होती हैं, 5 अवस्थाः भवन्ति। काः काः अवस्थाः? आरम्भ यत्न प्राप्त्यासा नियताप्ति फलागमाः इति। तर्हि आरम्भ इति एका अवस्था, यत्नः इति अपरा अवस्था, नियताप्त्यासा इति तृतीया अवस्था, नियताप्तिः इति चतुर्था अवस्था, फलागमः इति पञ्चम अवस्था। तर्हि अत्र पश्यतु, आरम्भः इत्यस्य कः अर्थः? तर्हि अधुना वयम् एकैकं कार्यस्य अवस्था, नाम एकैकं कृत्वा कार्यस्य 5 अवस्थाः पश्यामः। प्रथमा अवस्था अस्ति आरम्भः इति।
तर्हि पश्यतु आरम्भः इत्यस्य किं लक्षणम् उच्यते भवेत् आरम्भ औत्सुक्यं यन्मुख्यफलसिद्धये यत् मुख्यफलं भवति तस्य मुख्यफलस्य कोई भी कार्य हम करते हैं उसकी कुछ जो आशा होती है फल की आशा होती है कुछ तो मुख्य फल होता है गौण फल कुछ होते हैं और मुख्य फल भी कुछ होते हैं यथा इदानीं वयं पठामः अस्माकं मुख्यफलं किम् अस्ति उद्योगप्राप्तिः इदानीं पूर्वम् आसीत् या विद्या सा विमुक्तये परन्तु इदानीन्तनसमाजे वयं पश्यामः या विद्या सा नियुक्तये नियुक्तिः आवश्यकी उद्योगः आवश्यकः तर्हि यत् मुख्यफलं भवति तस्य मुख्यफलस्य सिद्धिनिमित्तं यन्मुख्यफलसिद्धये यत् औत्सुक्यं भवति उत्सुकता उत्साहः अस्माकं मनसि या इच्छा आदौ भवति सा इच्छा एव अथवा या नाम यः उत्साहः भवति कार्यं कर्तुम् अन्तर्निहितः उत्साहः एव यत् औत्सुक्यं वर्तते किमर्थं मुख्यफलसिद्धये यत् औत्सुक्यं भवति तत् किं भवेत् अथवा कः भवेत् आरम्भः भवेत् तर्हि मुख्यफलसिद्धये यत् औत्सुक्यं तत् आरम्भः भवेत् इति अस्ति पश्यतु उदाहरणं दीयते यथा रत्नावल्यां रत्नावली अन्तःपुरनिवेशार्थं यौगन्धरायणस्य औत्सुक्यं रत्नावल्यन्तःपुरनिवेशार्थं यौगन्धरायणस्य औत्सुक्यम् अभवत् रत्नावलीनाटिकायाम् एवं नायकनायिकादीनाम् अपि औत्सुक्यम् आकरेषु बोधव्यं भवन्तः अपि ज्ञातुम् अर्हन्ति नायकनायिकानां यत् औत्सुक्यं भवति उभयोः मेलनार्थं यत् औत्सुक्यं भवति तदेव आरम्भः इति वक्तुं शक्नुमः इदानीं यथा अभिज्ञानशाकुन्तलं वयं पश्यामः तत्र दुष्यन्तः यदा शकुन्तलां पश्यति तदानीं तस्य मनसि दुष्यन्तस्य मनसि किञ्चन औत्सुक्यं भवति शकुन्तलां प्राप्तुं प्रेमविषयिणी भावना जागृता भवति तर्हि तदेव औत्सुक्यम् आरम्भः इति कथ्यते ततः एव आरम्भः भवति ततः एव लव् स्टोरी आरम्भः अग्रे पुनः गमनं भवति तर्हि तदेव नाटके आरम्भः इति कथ्यते प्रयत्नः नाम किं प्रयत्नस्तु फलावाप्तौ व्यापारोऽति त्वरान्वितः फलावाप्तौ फलस्य अवाप्तिः फलावाप्तिः तस्मै अथवा तस्यां फलावाप्तौ सप्तमी अस्ति फलस्य प्राप्तौ अतित्वरान्वितः व्यापारः प्रयत्नः भवति प्रयत्नस्तु फलावाप्तौ व्यापारोऽति त्वरान्वितः परीक्षायां प्रश्नः आगच्छति फलावाप्तौ व्यापारोऽति त्वरान्वितः कः प्रयत्नः प्रयत्नः नाम चेष्टा इदानीं पश्यतु नायिका दृष्टा नायकेन परन्तु नायिकां प्राप्तुं नायकेन काचित् चेष्टा विधीयते कश्चन प्रयत्नः विधीयते अतः आरम्भः तु कृतः तर्हि प्रयत्नेन विना कथं कार्यस्य समाप्तिः भविष्यति फलस्य प्राप्तिः कथं भविष्यति अतः पुनः पुनः यत्नः विधातव्यः भवति यथा वयम् इदानीं परीक्षायाः कृते सिद्धतां कुर्वाणाः स्म तर्हि तस्मिन् काले अस्माकं यत्नः कीदृशः भवेत् पुनः पुनः यत्नः करणीयः भवति यः व्यापारः भवति सः अतित्वरान्वितः भवति त्वरायुक्तः भवति शीघ्रता मन्दं यत्नः नापेक्षितः अतः फलावाप्तौ अतित्वरान्वितः व्यापारः कः प्रयत्नः इति उच्यते तत्र रत्नावल्यामेव तथापि नास्त्यन्यो दर्शनोपाय इति तथा तथा आलिख्य यथा समीहितं करिष्यामि इति तत्र प्रतिपादितः रत्नावल्याश्रित्रचित्रलेखनादि वत्सराजसङ्गमोपायः रत्नावलीद्वारा चित्रलेखनादि यत् कृतमस्ति तत् तत्र प्रयत्नत्वेन गृह्यते यथा रामचरिते अपि समुद्रबन्धनादि पश्यतु कार्यं तु अस्ति रावणबद्धं वयमिदानीं दृष्टवन्तः रावणबद्धं रामचरिते कार्यम् अस्ति परन्तु तस्य कार्यस्य सिद्धिनिमित्तं यत्नः करणीयः
रामस्य मनसि या उत्सुकता आगता सीतां प्राप्तुं सः आरम्भः। इदानीं सुग्रीवेण सह तत्र गत्वा पुनः मैत्रीस्थापना कृता, पुनः हनुमान् तत्र प्रेषितः, कुत्र अस्ति इति सीता दृष्ट्वा सः आगतः हनुमान्। तदनन्तरं हनुमता श्रीरामः सूचितः। तदनु तत्र यत्नः क्रियते, तत्र सेतुबन्धः निर्मीयते। तर्हि सेतुबन्धः अपि समुद्रबन्धनमपि किमुच्यते? तत्र प्रयत्नः इति उच्यते। पुनः तत्र तृतीया अवस्था या भवति सा भवति प्राप्त्यासा। पश्यतु, प्राप्ति आशा, आशा यत्र अस्ति तत्र निश्चितता न भवति। इदानीम् अस्माभिः एकः वृक्षः दृश्यते मार्गे, तत्र आम्रफलं पक्वमस्ति। इदानीं तु सर्वत्र रसालः दृश्यते, आम्रफलम्, ऐषमः तु बहु आम्रफलं भुज्यते जनैः। तर्हि आम्रफलं दृष्टं, तर्हि तत्र प्रयत्नः कृतः गत्वा भोक्तुं, परन्तु इदानीम् आम्रवृक्षे आरुह्य यदा आम्रफलं चीयते अस्माभिः, तस्मिन् समये कश्चन आगच्छति, तदापि अस्माकं मनसि प्राप्तेः आशा अस्ति। इदानीं पर्यन्तम् आशा न गता, परन्तु प्राप्तिः तु न अभवत्। यावत् पर्यन्तं प्राप्तिः न भवति तावत् पर्यन्तं मनसि आशा भवति, परन्तु मध्ये मध्ये विघ्नाः आगच्छन्ति, समस्याः आगच्छन्ति। तर्हि पश्यतु, प्राप्त्याशा इत्यस्य लक्षणं किमस्ति? उपाय अपाय शङ्काभ्यां प्राप्त्याशा प्राप्तिसम्भवः इति। प्राप्तिसम्भवः अस्ति, प्राप्त्याशा एव उच्यते। किम्? उपाय अपाय शङ्काभ्याम्, उपायः अपायः अपि, उपायः अस्ति, अपायः अपि वर्तते। अपायः नाम विघ्नः, समस्या, अपायः, तत्र उपायः अपि अस्ति। तर्हि तत्र बहव्यः समस्याः भवन्ति, उपायः अपि ज्ञायते, प्राप्तिसम्भवः अस्ति, परन्तु प्राप्तिः न जाता। यथा तत्र रत्नावल्यां तृतीयङ्के वेशपरिवर्तनाभिसरणादेः सङ्गमोपायाद्वासवदत्तालक्षणापायशङ्कया जान् अनिर्धारितैकान्तसङ्गमरूपफलप्राप्तिः प्राप्त्याशा। उदाहरणं तथा न पृच्छ्यते परीक्षायां, लक्षणं तु अवश्यं ज्ञातव्यं। तर्हि पश्यतु, प्राप्त्याशा यत्र भवति, आशा अस्ति चेत् निश्चितता तु नास्ति। निश्चितता यत्र अस्ति पुनः आशा किमर्थं? यावत्पर्यन्तं निश्चितता न भवति तावत्पर्यन्तम् आशा भवति। यदा नायिका अङ्गीकृतवती, आम् अहं भवन्तम् इच्छामि, तदनन्तरं प्राप्त्याशा न भवति, तत्र तु निश्चितता अभवत्, नाम नियतं जातं। परन्तु यावत्पर्यन्तं नायिका न वदति पुनः एषः प्रयत्नः विधीयते। तर्हि तत्र प्राप्तिसम्भवः भवति, उपायः अस्ति, अपायः अपि अस्ति। तर्हि प्राप्त्याशायाम् उपाय अपाय शङ्काभ्यां प्राप्तिसम्भवः भवति। अन्यत्रापि अस्माभिः द्रष्टुं शक्यते यत्र समस्याः भवन्ति इति। बहवः विघ्नाः सम्भवन्ति कार्ये, यत्र नाम विघ्नाः आगच्छन्ति, पुनः विघ्नस्य उपशमनमपि भवति, विघ्नस्य समाधानमपि भवति, परन्तु प्राप्तिः तु न भवति। प्राप्तेः आशा तु अस्ति एव, तर्हि प्राप्त्याशा। तदनु चतुर्था अवस्था भवति, या चतुर्थी अवस्था, कार्यावस्था भवति अपायभावतः प्राप्तिः नियताप्तिस्तु निश्चिता। इदानीं प्राप्तिः निश्चिता। कथं प्राप्तिः निश्चिता? अपाय अभावतः। अपायः नाम विघ्नः, समस्या। इदानीं विघ्नः नास्ति, समस्याः न सन्ति, तर्हि अपायस्य अभावः वर्तते। तर्हि अपायाभावत्वात् अपायभावतः प्राप्तिः इदानीं कथं जाता? निश्चिता। आम्, अवश्यं प्राप्स्यामि, अवश्यं सफलः भविष्यामि। तर्हि यत्र निश्चिता भवति प्राप्तिः, निर्धारिता भवति प्राप्तिः, तत्र नियताप्तिः, नियतम् आप्तम् अथवा नियता आप्तिः, नियताप्तिः। नियता नाम निश्चिता। तर्हि यावत्पर्यन्तं निश्चितं न भवति तत्र प्राप्त्याशा भवति। यदा निश्चिता भवति प्राप्तिः तत्र नियताप्तिः इति उच्यते। तर्हि कदा निश्चिता भविष्यति प्राप्तिः?
यदा अपायस्य अभावः भविष्यति, विघ्नानाम् अभावः भविष्यति, पुनः पुनः विघ्नाः न आगमिष्यन्ति। यथा इदानीं पार्वती तपस्यां कुर्वती आसीत् तस्मिन् समये महादेवः तत्र अगच्छत्, तदनन्तरं परीक्षा कृता, तत्र विघ्नाः सम्भवन्ति, तपस्या भग्नार्थं विघ्नाः सम्भवन्ति। परन्तु पार्वत्याः मनसि शिवं प्राप्तुम् आशा तु अस्ति, प्राप्त्याशा अस्ति, परन्तु यदा पार्वती जिता, पुनः शिवः स्वरूपं वटुरूपं त्यक्त्वा पुनः स्वरूपम् आगतवान्, तदनन्तरं पार्वत्याः हस्तः धृतः, तदनन्तरं पार्वत्याः मनसि या आप्तिः भवति, नाम प्राप्तुं या इप्सा भवति, सा निश्चिता, तत्र पुनः विघ्नाः नागताः। तर्हि विघ्नस्य अभावः यत्र भवति, अपायस्य अभावः यत्र भवति, तत्र प्राप्तिः निश्चिता भवति, सा अवस्था नियताप्ति इति उच्यते। यथा अपायभावात् निर्धारित ऐकान्तफलप्राप्तिः भवति, निर्धारिता अपि भवति फलप्राप्तिः। यथा रत्नावल्यां राजा देवीप्रसादनं त्यक्त्वा नान्यम् अत्र उपायं पश्यामि इति देवीलक्षणपायस्य प्रसादेन निवारणात् नियता फलप्राप्तिः सूचिता इति। सा अवस्थाफलयोगः स्यात् यः समग्रफलोदयः भवति, सा अवस्था किमुच्यते? फलयोगः इति उच्यते। फलयोगः नाम फलागमः इति। यत्र समग्रफलोदयः भवति, नाम इदानीं फलप्राप्तिः तु जाता एव, निश्चिता तु आसीत्, इदानीं फलप्राप्तिः जाता, नायकनायिकयोः मेलनमपि अभवत्। तर्हि तथैव समग्रफलोदयः यत्र भवति, समग्रफलस्य उदयः यत्र भवति, सः किं स्यात्? फलयोगः स्यात्। सा अवस्था फलयोग इति कथ्यते। यथा तत्र उदाहरणं रत्नावल्यां रत्नावलीलाभश्चक्रवर्तित्वलक्षण फलान्तरलाभसहितः। रत्नावलीलाभः, रत्नावली अपि प्राप्ता, चक्रवर्तित्व अपि प्राप्तं, राजा अपि अभवत्। यथा इदानीं रामायणे पश्यतु, रावणवधः अभवत्, तदनन्तरं सीता आगता, पुनः अभिषेकः भवति रामचन्द्रस्य, एतत् सर्वं तत्र फलागमः नाम फलप्राप्तिः एव। अत्र अपायः नास्ति, उपायः अपि नास्ति, नाम किमपि निश्चिता इति आसीत्, परन्तु इदानीं या प्राप्तिः निश्चिता, सा प्राप्तिः प्राप्ता, नियताप्तिः इदानीं पूर्णताम् अयात्। तर्हि यत्र फलोदयः भवति, फलागमः इति उच्यते, तर्हि सा अवस्था फलयोगः इति अत्र अस्ति नामान्तरं, यः समग्रफलोदयः इति भवति। तत्र वयम् अभिज्ञानशाकुन्तले द्रष्टुं शक्नुमः, यथा नायकनायिकयोः मेलनं भवति, अन्तिमाङ्के अपि पश्यतु, यदा दुष्यन्तः शकुन्तलां परिचिनोति, तदनन्तरं सा सन्तुष्टा शकुन्तला, तदनु उभयोः मेलनं भवति। तर्हि तत्र फलागमः, मध्ये बहवः विघ्नाः गताः, तत्र दुर्वाससः अभिशापः प्राप्तः, मध्ये पुनः शकुन्तला दुःखिता अभूत्, दुष्यन्तः न परिचिनोति शकुन्तलां, तत्र समस्याः भवन्ति। एतत् सर्वं जीवने अस्माकं कार्ये अपि बहवः विघ्नाः आगच्छन्ति। वयं कार्यस्य आरम्भं कुर्मः, तदर्थं प्रयत्नं कुर्मः, मध्ये मध्ये विघ्नाः आगच्छन्ति, विघ्नानाम् उपशमनं भवति, तत्र प्राप्त्याशा भवति, तदनन्तरं विघ्नाः दूरे गच्छन्ति, नियताप्तिः भवति, पुनः विघ्नस्य अभावे सति फलप्राप्तिः भवति, तत्र फलागमः इति उच्यते। एवं कार्यस्य 5 अवस्थाः ग्रन्थकारेण सूचिताः वर्तन्ते। एताः कार्यावस्थाः यदा अर्थप्रकृतिभिः सह यथासङ्ख्यं मिलन्ति, तदनन्तरं सन्धिः भवति। तर्हि सन्धिः कथं सम्भवति, सन्धेः प्रकाराः के सन्ति, कथं तेषां स्वरूपं, कथं तेषाम् अङ्गानि सन्ति, तत्सर्वं वयम् आगामिन्यां कक्षायाम् आलोचयामः। तर्हि अहं चिन्तयामि इमे विषयाः कार्यावस्थाम् अधिकृत्य ये विषयाः सम्प्रति आलोचिताः, ते भवताम् उपकाराय स्युः। यदि भवन्तः चिन्तयन्ति एताः सूचनाः, इमे विषयाः अन्येपि जानीयुः, अन्येषां कृतेपि लाभाय कल्पते, तर्हि अन्यत्र भवतां मित्रेभ्यः छात्रेभ्यश्च
प्रेषयन्तु येन सर्वेपि लाभान्विताः स्युः। तर्हि मित्राणि, भवतां सर्वेषां कृते हार्दाः शुभकामनाः वितीर्य विरमामि विस्तरात्। जयतु भारतं, जयतु संस्कृतं। धन्यवादाः। पुनर्मिलामः।